मंडलो देवो दक्षिणपाणियुग्मविलसद्बोधाङ्कचक्रायुधः वामोदग्रकरेदरं तदितरेणाश्लिष्य दोष्णारमां हस्ताग्रे धृतपुस्तकः सदयतां हंसो हिरण्यच्छदः। सहस्रनामारम्भः। ओं श्रीं हंसो हमैं ओं क्लीं श्रीः श्रियः श्रीविभूषणं परो रजाः परब्रह्मा भूर्भुवः सुवरादिमः भास्वान् भागश्च भगवान् स्वस्ति स्वाहा नमस्वधा। श्रौषट् वौषडलं हुं फट् हुं ह्रीं क्रों ह्लौं यथा तथा। कर्कग्रीवः कलानाथः कामदः करुणाकरः कमलाध्युषितोत्सङ्गः क्षये काली वशानुगः निषच्चोपनिषच्चाधा नीचैरुच्चैः समं सः शश्वद्युगपदह्नाया शनेरैको बहुध्रुवः भूतभृद्भूरिदः साक्षी भूतादिः पुण्यकीर्तनः भूमा भूमिरधोन्नद्धा रुहूतः पुरुष्टुतः प्रफुल्लपुण्डरीकाक्षः परमेष्टि प्रभावनः प्रपुर्भर्गः सतां बन्धुर्भयध्वंसी भवापनः उज्जन्नुरुषः हंकृदुरुगाय उरुक्रमः उदारस्त्रियुगस्त्यात्मा निदानं निलयो हरिः हिरण्यगर्भो हेमांगो हिरण्यश्मश्रुरीसिता हिरण्यकेशो हिमः हेमवासा हितैषिणः आदित्यमण्डलान्तस्थो मोदमानः समूहनः सर्वात्मा जगदाधारः सन्निधिः सारवान् स्वभूः गोपतिर्गोहितो गोपी केशवः किन्नरेश्वरः मायी मया विकृतिकृत् महेशानो महामहः ममा मिमि मुमु मृमृ मृ मृ मे मैं तथैव च मो मौं बिन्दुर्विसर्गश्च ह्रस्वो दीर्घः प्लुतस्वरः उदात्तश्चानुदात्तश्च स्वरितः प्रचयस्तथा कं घं गं घं ज्ञं च चं छं जं झुं ज्ञं टं ठमेव च डं ढं णं तं धं च दं च धं नं पं फं बमेव च भं मं यं रं लं च वं च शं शं सं हं लमेव च क्षं यमो व्यञ्जनो जिह्वा मूलीयोऽर्धविसर्गवान् उपात्मानीय इति च संयुक्ताक्षरमेव च पदं क्रियाकारकश्च निपातो गतिरव्ययः सन्निधिर्योग्यताकाङ्क्षा परस्परसमन्वयः वाक्यं पद्यं सम्प्रदायो भावः शब्दार्थलालितः व्यञ्जनालक्षणासिक्तिः पाकोरीतिरलङ्कृतिः शय्या प्रौढध्वनिस्तद्वत्काव्यं सर्गः क्रियारुचिः नानारूपप्रबन्धश्च यशः पुण्यं महद्धनं व्यवहारपरिज्ञानं शिवेतरपरीक्षयः सद्यः परमनिर्वाणं प्रियपद्योपदेशकः संस्कारः प्रतिभा शिक्षा ग्रहणं धारणं श्रमः आसुतास्वादिमा चित्रं विस्तारश्चित्रसंविधिः पुराणमितिहासश्च स्मृतिः सूत्रं च संहिता आचार आत्मनस्तुष्टिराचार्याज्ञानतिक्रमः श्रीमान् श्रीगीशः श्रियः कान्तः श्रीनिधिः श्रीनिकेतनः श्रेयान् हयाननः श्रीदः श्रीमयः श्रितवत्सलः हंसः शुचिषदादित्यो वसुश्चन्द्रो अन्तरिक्षसत् होता च वेदिषद्यो निरतिद्रोणसध्यवहि
ऋषन्मृत्युश्च वरसदमृतं चर्तसत्वृषः व्योमसद्विविधस्फोटशब्दार्थव्यङ्ग्यवैभवः अब्जारसस्वादुतमो गोजागेयो मनोहरः ऋतज्जा सकलं भद्रमद्रिजास्थैर्यमुत्तमं ऋतं समज्ञात्वनृतं बृहत्सूक्ष्मवशानुगः सत्यं ज्ञानमनन्तं यत् तत्सब्रह्ममयोच्युतः अग्रे भवन्नगो नित्यः परमः पुरुषोत्तमः योगनिद्रापरस्वामी निध्यानपरनिर्वृतः रसो रस्यो रसयिता रसवान् रसिकप्रियः आनन्दो नन्दयन् सर्वान् आनन्दी हयकन्धरः कालः कालश्च कालात्मा कालाभ्यद्वितजागरः कालसाचिव्यकृत्कान्ता कथितव्याधिकार्यकः दृग्जञ्चनोदञ्चनोद्यल्लयसर्गो लघुक्रियः विद्यासहायो वागीशो मातृका मण्डलीकृतः हिरण्यं हंसमिथुनस्मीशानः शक्तिमान् जयी गृहमेधी गुणे श्रीभू नीलालीलैकलालसः अंकेनो दूह्यवाग्देवी चामार्यकमुपाश्रयः वेद वेदान्तशास्त्रार्धतत्त्वव्याख्यानतत्परः ह्लौं हुलूं हं हं हयो हंसूं हं सां हंसीं हसूं हसौं हसूं हं हरिणो हारी हरिकेशो हरेडितः सनातनो निबीजः सन्नव्यक्तो हृदयेशयः अक्षरक्षरजीवेशः क्षमीक्षयकरोच्युतः कर्ता कारयिता कार्यं कारणं प्रकृतिः कृतिः क्षयक्षयमनामार्धो विष्णुर्जिष्णुर्जगन्मयः संकुचन् विकचन् स्थाणुर्निर्विकारो निरामयः शुद्धो बुद्धः प्रबुद्धश्च स्निग्धो मुग्धः समुद्धतः संकल्पदो बहुभवन् सर्वात्मा सर्वनामभृत् सहस्रशीर्षः सर्वज्ञः सहस्राक्षः सहस्रपात् व्यक्तो विराट् स्वराट् सम्राट् विश्वग्रूप वपुर्विधुः मायावी परमानन्दो मान्यो मायातिगो महान् वटपत्रशयो बालो ललन् आम्नाय सूचकः मुखन्यस्तकरग्रस्तपादाग्रपटलः प्रभुः नैद्रीहासाश्वसम्भूत ज्ञाज्ञसात्विकतामसः महार्णवाम्बुपर्यङ्कः पद्मनाभः परात्परः ब्रह्मभूर्ब्रह्मभयभृत् हरिरोमुपदेशकृत् मधुकैटभनिर्माता मत्तब्रह्ममदापहः वेदो विलापवागाविर्दयासारो मृषार्धदः नारायणास्त्रनिर्माता मधुकैटभमर्दनः वेदकर्ता वेदभर्ता वेदहर्ता विदाम्बरः पुंखानुपुंखहेषाढ्यः पूर्णषाड्गुण्यविग्रहः लालामृतकणव्याजवान्तनिर्दोषवर्णकः उल्लोलध्वानधीरोद्युत चैर्हलहलध्वनिः कर्णादारभ्य कल्मात्मा कविः क्षीरार्णवोपमः सिंही चक्री गदी खड्गी शांगी निर्भयमुद्रकः चिन्मुद्रा चिह्नितो हस्ता तलविन्यस्तपुस्तकः विद्यानाम्नीं श्रियं शिष्यां वेदयन् निजवैभवम् अष्टार्णगम्यो अष्टभुजो व्यष्टिसृष्टिकरः पिता अष्टैश्वर्यप्रदो हृष्यदष्टमूर्तिपितृस्तुतः आनीतवेदपुरुषो विधिवेदोपदेशकृत् वेदवेदाङ्गवेदान्तपुराणस्मृतिमूर्तिमान्